उमामहेश्वरस्तो नमः शिवाभ्यां नव यौवनाभ्यां परस्पराश्लिष्टवर्धराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुवाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्जिविष्णीन्द्रसुपूजिताभ्यां विभूतिपाणिरविलेवनाभ्याम् िवाभ्यां जगदीशराभ्यां जगल्पदिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमः शिवाभ्यां परमौषधाभ्याम् पञ्जुजाक्षरी पञ्जरञ्जिताभ्यां प्रपञ्च सृष्टिस्थितिसंस्कृताभ्यां नमो नमः शङ्करपार्वतीभ्यं नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तकृतं भुजाभ्याम् अशेषलोकैकहितंकराभ्याम्

अशेषलोकैकविशेषिताभ्याम् अगुण्ठिदाभ्यां स्मृतिसंहृदाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैशानरलोचनाभ्यां राकाशशङ्कापमुखाम्बुजाभ्याम् नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जडिरन्धराभ्यां जरामृदिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां च्छदा मल्लिकदामहृद्भ्यां शोभावदीशान्तपदीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालवाभ्यां जगत्त्रयैरक्षणभत्रहृभ्यां समस्तदेवासुरपूजिताभ्याम् नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पदे द्वादशं नरोय ससंवसौभाग्यफलानि पुन्दे सदायुरन्दे शिवलोगमे